अभिवादये अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी फ्रांस यात्रायाः अन्तिमे चरणे प्राप्तवान् पेरिस् नगरम्। ऐषमः विवाटेक् इत्याख्यं सम्मेलनं सम्बोधयेत् असौ। भारतीय समुदायैः सह अपि कुर्यात् संवादम्। पेरिस् नगरे भारतीय समुदायेन प्रधानमन्त्रिणः मोदिनः कृतं भव्यं स्वागतं। जनाः जय श्रीराम, भारत माता की जय, मोदी मोदी इत्येतानि उद्घोषवाक्यानि उच्चारितवन्तः। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या अद्य प्रभृति मध्यप्रदेश ओडिशा राज्ययोः 5 दिवसीयं प्रवासं कुर्यात्। बैतूल इत्यत्र अद्य आदिवासी शक्तीकरण कार्यक्रमे भवेत् असौ समुपस्थिता। पूर्वोत्तरवर्ति क्षेत्रे कतिपयेषु भागेषु अथ पश्चिमबङ्गालराज्यस्य आर्द्रक्षेत्रेषु अद्य अतिवृष्टिपरा नारङ्गवर्णीया सञ्चेतना। दिल्ली, हरियाणा, चण्डीगढ़, पंजाब, हिमाचल, उत्तराखण्ड इत्येतेषु स्थानेषु झञ्झावातस्य अस्ति सम्भावना। महिलावर्गीयायां क्रिकेट क्रीडायाः विश्वचषकप्रतियोगितायां भारतस्य क्रमशः द्वितीयवारं जयः। नीदरलैण्ड्स् दलं 95 धावनाङ्कैः पराजितम्। धावनाङ्कनदृशा भारतीयदलस्य विशेषजयः अस्ति एषः। प्रधानमन्त्री नरेन्द्र मोदी फ्रांस देशस्य यात्रायाः अन्तिमे चरणे पेरिस् नगरं प्राप्तवान् अस्ति। प्रधानमन्त्री तत्र ऐषमः विवाटेक् इत्याख्यं सम्मेलनं सम्बोधयेत्। भारतीय समुदायेन सह अपि असौ तत्र संवादं कुर्यात् इति। पेरिस् नगरे प्रधानमन्त्रिणः भव्यं स्वागतम् अभवत्। तदीयाभिनन्दनार्थं भारतीयसमुदायस्य जनाः अतिमात्रं तत्र उपस्थिताः आसन्। स्वागतोत्सुकैः जनैः तत्र जय श्रीराम, भारत माता की जय, मोदी मोदी इत्येते उद्घोषाः कृताः। प्रधानमन्त्रिणा अपि करबद्धमुद्रया समेषाम् अभिवादनं कृतम् अथ तेषां प्रति आभारः प्रकटितः। फ्रांस देशस्य पेरिस् नगरे ऐषमः विवाटेक् सम्मेलने भारतस्य नवोद्यमसमवायाः सम्मिलिताः जायन्ते। तत्रैव न्यूरोलीप् इत्याख्यः समवायः अपि तत्र सहभागितां करोति। अस्य एव समवायस्य संस्थापकः डॉक्टर कुमार बागरोडिया इत्यसौ समवायगतं नवाचारं विज्ञापितवान्। एक इनिशिएटिव लॉन्च कर रहे हैं, द ग्लोबल ब्रेन फर्स्ट इनिशिएटिव। अभी जैसे माननीय मंत्री जी ने भी स्टेज पर कहा कि आगे जाकर एआई ह्यूमन से आगे हो सकता है, तो हमें उन ब्रेन्स को प्रिजर्व करना है जो बाकी मानव जाति के लिए कल्याण करते हैं। तो अपना जो पॉपुलेशन है वो 8.1 बिलियन मतलब 810 करोड़ की जो ग्लोबल पॉपुलेशन है, उसमें करीबन सिर्फ 81,000 लोग हैं। आप अगर उनके ब्रेन्स को पावरफुल रखेंगे तो वो सही डिसीजन ले पाएंगे बाकी लोगों के लिए, चाहे वो वर्ल्ड प्राइम मिनिस्टर्स हैं, प्रेसिडेंट्स हैं, बैंकर्स हैं, आप जैसे मीडिया वाले हैं जो लोगों को इन्फ्लुएंस कर सकते हैं अपने डिसीजन से। तो ये हम एक इनिशिएटिव यहाँ लॉन्च कर रहे हैं।
इतः पूर्वं फ्रांस् देशस्य एवियन् नगरे प्रधानमन्त्री नरेन्द्र मोदी संयुक्तराज्यामेरिकादेशस्य राष्ट्रपतिं डोनाल्ड ट्रम्प इत्येतं मिलितवान्। एतस्मिन् अवधौ उभयोः नेत्रोः मिथः आत्मीयः भावः दृष्टिङ्गतः। संयुक्तराज्यामेरिकादेशस्य राष्ट्रपतिना प्रधानमन्त्रिणः नेतृत्वं भृशं प्रशस्तं। तत्रैव च प्रधानमन्त्री पश्चिमैशिया क्षेत्रे शान्तिसम्बद्धान् राष्ट्रपतेः ट्रम्प इत्येतस्य प्रयासान् प्रशंसितवान्। प्रधानमन्त्री नरेन्द्र मोदी यूक्रेन राष्ट्रपतिं वोलोदिमीर् ज़ेलेन्स्की इत्येतं मिलितवान्। नेत्रोः एतत् हि मेलनं फ्रांस् देशस्य एवियन् नगरे सञ्जातम्। सहैव प्रधानमन्त्री नरेन्द्र मोदी यूरोपीय आयोगस्य अध्यक्षया उर्सुला वॉन डेर् लेयेन् इत्येतया अथ यूरोपीय परिषदः च अध्यक्षेण एंटोनियो कोस्टा इत्यनेन सह द्विपक्षीयम् उपवेशनमपि कृतवान्। G7 इति शिखरसम्मेलनात् पृथक् प्रधानमन्त्रीवर्यः जर्मनी देशस्य चान्सलर् पदासीनेन फेडरिक् मर्ज इत्यनेन सह मेलनं विहितवान्। उभाभ्यां नेतृभ्यां द्विपक्षीयसम्बन्धानां प्रगतेः समीक्षा कृता अथ व्यापार, ऊर्जा, नवाचार, शिक्षा इत्येतादृशानि क्षेत्राणि आलक्ष्य चर्चा कृता। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या अद्य प्रभृति जून् मासस्य 22 दिनाङ्कं यावत् मध्यप्रदेश ओडिशा राज्ययोः यात्रायां भवेत्। राष्ट्रपतिवर्या अद्य मध्यप्रदेशस्य बैतूलनगरं प्राप्नुयात्, यत्र असौ प्रजापिता ब्रह्मकुमारी ईश्वरीय विश्वविद्यालयेन आयोज्यमाने जनजातीय समाज शक्तीकरण विषयके कार्यक्रमे सम्मिलिता भवेत्। एतदनु श्वः राष्ट्रपतिवर्या मध्यप्रदेशस्य ओंकारेश्वरस्थले अन्ताराष्ट्रीये सिकल सेल इत्याख्ये दिवससम्बद्धे समारोहे सम्मिलिता भवेत्। तस्मिन्नेव दिवसे राष्ट्रपतिः ओडिशाराज्यस्य रायरङ्गपुरे विविधयोजनानाम् उद्घाटनं कुर्यात् इति। केन्द्रीय कृषि कृषक कल्याण मंत्री शिवराज सिंह चौहानः गतदिने पटना नगरस्य बृहत्तमस्य चिकित्सालयस्य पीएमसीएच इत्याख्यस्य भ्रमणम् अकरोत्। एतस्मिन् अवधौ असौ रोगिभ्यः प्रदीयमानानां सेवानाम् अथ तत्र प्रचाल्यमानानां निर्माणकार्याणाम् अपि विषये सूचनां प्राप्तवान्। अवधेयास्पदमस्ति यत् पीएमसीएच इत्येतस्य चिकित्सालयस्य पुनर्निर्माणपरं कार्यं विधीयते। विस्तारणस्य अनन्तरम् अयं चिकित्सालयः देशस्य अथ विश्वस्य बृहत्तमेषु चिकित्सालयेषु सम्मिलितः जायेत। एतेन सममेव वर्तमाने अनेकेषां भवनानां निर्माणकार्यं तत्र हि सम्पन्नम् इति। प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वे केन्द्रप्रशासनस्य 12 वर्षाणां सम्पूर्त्यवसरे केन्द्रीयमन्त्री शिवराज सिंह चौहानः प्रतिपादितवान् यत् एतस्मिन् अवधौ देशेन प्रगतेः विकासस्य अथ जनकल्याणस्य नवम् ऐतिह्यं विरचितम्। एतस्मिन् अवसरे असौ कथितवान् यत् देशेन स्पष्टानां जनहितनीतीनां माध्यमेन नैकाः महत्त्वपूर्णाः उपलब्धयः समर्जिताः इति। प्रधानमंत्री श्रीमान नरेंद्र मोदी जी के प्रधानमंत्रित्व काल के 12 यशस्वी वर्ष पूरे हुए हैं। इन 12 वर्षों में प्रगति, विकास और जन कल्याण का एक नया इतिहास रचा गया है। उनके नेतृत्व में एक विकसित भारत, गौरवशाली भारत, समृद्ध भारत, शक्तिशाली भारत और आत्मनिर्भर भारत के निर्माण का महायज्ञ चल रहा है। ऐषमः अन्ताराष्ट्रीय योग दिवसस्य उपलक्ष्ये दक्षिणाफ्रीकादेशे योगस्य अथ भारतीय सांस्कृतिक न्यासस्य प्रचारोद्देश्येन जोहान्सबर्ग स्थितेन भारतीय वाणिज्य दूतावासेन नेल्स्प्रूट् नगरस्य लोवेल् नेशनल बॉटनिकल गार्डन इत्याख्ये उद्याने एकस्य भव्यस्य कर्टेन् रेजर अर्थात् प्रारम्भसूचकस्य योगसत्रस्य आयोजनं कृतम्। प्राकृतिकसौन्दर्यलसिते एतस्मिन् स्थले समायोजिते कार्यक्रमे योगप्रेमिणः, भारतीयसमुदायस्य सदस्याः, स्थानीयनागरिकाः अथ विभिन्नसङ्घटनानां प्रतिनिधयः उत्साहपूर्वकं भागं गृहीतवन्तः।
सांसदपदासीनायाः अपराजिता षडङ्गी इत्येतस्याः अध्यक्षतायां संयुक्तसंसदीयसमित्या ह्यः दिल्लीसचिवालयस्य भ्रमणं विहितम्। अनया समित्या संविधानस्य 63-तमस्य संशोधनपरस्य विधेयकस्य, जम्मूकश्मीर पुनर्संघटन संशोधन विधेयकस्य अथ संघराज्यक्षेत्रगतस्य प्रशासनपरस्य संशोधन विधेयकस्य प्रावधानेषु विचारविमर्शः समाचरितः। तदनु पत्रकारवार्तायां जेपीसी इत्येतस्याः समित्याः अध्यक्षा अपराजिता षडङ्गी इत्यसौ संसूचितवती यत् दिल्ली प्रशासनेन विधेयकानां मूलभावनायाः अथ केन्द्रप्रशासनस्य भावानां समर्थनं कृतम् इति। सरकार गृह मंत्रालय चाहती है कि राजनीति में भ्रष्टाचार का उन्मूलन हो और अपराधीकरण को दूर किया जाए, और सबसे बड़ी बात है जो संवैधानिक मर्यादाएं हैं उनकी रक्षा हो, उन्हें सम्मान मिले। ऋतुविज्ञान विभागेन देशस्य पूर्वोत्तर दिग्वर्तिनि क्षेत्राय अथ पश्चिमबङ्गालराज्यस्य आर्द्रक्षेत्रेभ्यः वृष्टिपरा नारङ्गवर्णीया सञ्चेतना प्रकाशिता अस्ति। तत्रैव दिल्ली, हरियाणा, चण्डीगढ़, पञ्जाब, हिमाचलोत्तराखण्ड राज्येषु चक्रवातस्य सम्भावना प्रकटिता अस्ति। अपरत्र राजस्थानराज्यस्य बीकानेर, जयपुर, भरतपुर, अजमेर, कोटा, जोधपुर संभागानां केषुचित् भागेषु वृष्टेः सम्भावना अस्ति इत्यपि ऋतुविभागेन संसूचितम्। महिलावर्गीयायाम् आईसीसी T20 क्रिकेट क्रीडायाः विश्वचषकप्रतियोगितायां भारतीयदलस्य भव्यं प्रदर्शनं जायमानमस्ति। अनेन दलेन ह्यः क्रीडिते द्वन्द्वे नीदरलैण्ड्स् दलं 95 धावनाङ्कैः पराजितम्। धावनाङ्कनदृशा एषः भारतीयदलस्य विशेषजयः अस्ति। रविवासरे भारतीयदलं दक्षिणाफ्रीकादलेन साकं क्रीडिष्यति। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।